श्रीपद्मिनी समरुणोज्ज्वलकान्तिमन्तं मौनीश्रवृन्द सुरवन्ति नीरेजसम्भव मुकुन्द श्रीभास्करं भुवनबान्धवामाश्रयामि मार्ताण्डमी समखिलात्मकमं णिमादिकसिद्धिदं च आदस्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नदजनाश्रयमाश्रयामि सप्तास्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमति निर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणादिपमाश्रयामि पापातिरोगभयदुःखहरं शरण्यं संसारघाढतमसागरतारकं च हंसात्मकं निगमवेद्य महस्करं श्री भास्करं कमलबान्धवमाश्रयामि प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तिप्रियं सकलसाक्षिणमप्रमेयम् सर्वात्मकं सकलरोगहरं प्रसन्नम् श्रीभास्करं जगदगीश्वरमाश्रयामि ज्योतिस्वरूपमगसञ्चयनासकं च तापत्रयान्तकमनन्तशुभप्रदं का च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमहृष्टिदमाश्रितान निष्ठादधं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि आदित्यमातजनरक्षकमव्ययञ्च छायाधवं कनकरेत समग्निगर्भं सूर्यं कृपाळुमखिलाश्रयमादिदेवम् लक्ष्मीनृसिंहकविपालकमाश्रयामि फलश्रुति श्रीभास्कराष्टकमिदं परमं पवित्रम् यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासैः दीर्घायुरर्गफलवीर्यसुताधिकानि